इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झा। आदौ मुख्य वार्ताः। केन्द्रीय मन्त्रिमण्डलेन विकास वित्त संस्थानस्य संघटनाय स्वीकृतिः प्रदत्ता। संस्थेयं विपणिभ्यः विपुल राशि संचयने दीर्घकालिक वित्त संरक्षणे च विशेष भूमिकां निर्वक्ष्यति। अन्तः संसदीय संघस्य अध्यक्षः द्वारती पैचुको उक्तवान् यत् विश्वस्य बृहत्तम लोकतन्त्रं भारतं स्वीय नागरिकाणां राजनैतिक धार्मिक संस्थानानां च सम्मानाय प्रसिद्धम् अस्ति। असम पश्चिम बंगाल तमिलनाडु केरल पुदुच्चेरीषु नैर्वाचनिक प्रचाराभियानानि पराकाष्ठां भजन्ते। वित्तमन्त्री उक्तवती यत् केन्द्रं भारतीय रिजर्व बैंकेन सह निरन्तरं सम्पर्के अस्ति, येन भावि वित्तकोष विनियमने कुत्रापि अनियमितता न स्यात्। अपि च भारत इंग्लैण्डयोः मध्ये अनुवर्तमानायाः 20-20 क्षेपचक्रीयायाः क्रिकेट स्पर्धा मालिकायाः तृतीया स्पर्धा अद्य अहमदाबादे नरेन्द्र मोदी क्रीडांगणे आयोज्यते। केन्द्रीय मन्त्रिमण्डलेन विकास वित्त संस्थानस्य संघटनाय स्वीकृतिः प्रदत्ता। इदं संस्थानं भारतस्य प्रगत्यै वित्तीय विकासाय च कार्यं करिष्यति। मन्त्रिमण्डलैः सह उपवेशनानन्तरं वित्तमन्त्रिणा निर्मला सीतारमणेन नवदिल्ल्यां वार्ताहरान् सम्बोधयता एतदपि उक्तं यत् संस्थेयं विपणिभ्यः विपुल राशि संचयने दीर्घकालिक वित्त संरक्षणे च विशेष भूमिकां निर्वक्ष्यति। अवधेयमस्ति यत् एतद्विषयिणी घोषणा वित्तमन्त्रिणा वर्षस्यास्य वित्त संकल्पना प्रपत्रके कृतासीत्। अन्तःसंसदीय संघस्य अध्यक्षः द्वारते पैचिको उक्तवान् यत् विश्वस्य बृहत्तम लोकतन्त्रं भारतं स्वीय नागरिकाणां राजनैतिक धार्मिक संस्थानानां च सम्मानाय प्रसिद्धमस्ति। अमुना अद्य संसदः केन्द्रीय कक्षे भारतीय संसदः सम्बोधनावसरे एवं प्रतिपादितम्। अत्रावसरे श्री पैचिको उक्तवान् यत् सतत विकासस्य प्रतिमानं प्रवर्तयितुं भारतस्य वचनबद्धता अनुकरणीया अस्ति। सम्प्रति एतत् प्रतिमानं विश्वम् अनुसरति। श्री पैचुको इत्यनेन कोरोना महामार्याः सूच्यौषधानि अपि च अन्यानि औषधानि विश्वे उपलम्भयितुं भारतं प्रति आभारः प्रकटितः। ध्यानास्पदमस्ति यत् सर्वादौ संसदि एनं स्वागतीकुर्वता लोकसभाध्यक्षेण ओम बिरलया कथितं यत् कस्यापि देशस्य संसद अन्यदेशस्य संसदः सम्प्रभुता सम्बद्धानां निर्णयानां सम्मानं कुर्यात्। पश्चिम बंगाल विधानसभा निर्वाचनानां चतुर्थ चरणाय अधिसूचना प्रकाशनानन्तरं नामांकन प्रक्रिया प्रारब्धा। एतस्मै चरणाय मार्च मासस्य 23 दिनांकं यावत् नामांकनं कर्तुं शक्ष्यते। नामांकन पत्राणां परीक्षणं 24 दिनांके भविष्यति, अपि च 26 दिनांकं यावत् नामानि प्रत्यावर्तयितुम् अवसरः वर्तते। तत्रैव तमिलनाडु पुदुच्चेरी असम राज्येषु अपि विधानसभा निर्वाचनेभ्यः राजनैतिक क्रियाकलापाः द्रुतगत्या प्रवर्तन्ते। वित्तमन्त्री निर्मला सीतारमणः उक्तवती यत् केन्द्रं भारतीय रिजर्व बैंकेन सह निरन्तरं सम्पर्के अस्ति, येन भावि वित्तकोष विनियमने कुत्रापि अनियमितता न स्यात्। वक्तव्यमिदं वित्तमन्त्रिणा शासकीयेतर क्षेत्रेष् कतिपय वित्तीय संस्थानानां विफलतां रिजर्व बैंकस्य च सुदृढ नियामक व्यवस्थाम् आश्रित्य राज्यसभायां पृष्ठस्य उत्तररूपेण प्रदत्तम्। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रशासनेन उक्तं यत् महाराष्ट्र पंजाब कर्णाटक गुजरात तमिलनाडु राज्येष् प्रतिदिनं कोरोना संक्रमण प्रकरणानि वर्धमानानि सन्ति।
स्वास्थ्य मन्त्रालयेन संसूचितं यत् विगतास् चतुर्विंशति होरास् पञ्जीकृत प्रकरणेष् 79% प्रकरणानि पञ्चराज्येभ्यः एव सन्ति। महाराष्ट्रे 15,000+ नूतनानि प्रकरणानि विगते अहोरात्रे अंकितानि, यानि अखिल भारते सर्वाधिकानि सन्ति। एवमेव पंजाब राज्ये 18,000+ संख्याकानि, केरले च 1,000+ प्रकरणानि अधिगतानि। भारतं कोरोना सूच्यौषध प्रदानाभियाने प्रतिदिनं नूतनाः उपलब्धीः अधिगच्छति। स्वास्थ्य मन्त्रालयेन ज्ञापितं यत् विगते अहोरात्रावधौ 41,30,000+ जनेभ्यः कोरोना सूच्यौषधानि प्रदत्तानि, यद्धि काचित् बृहत्तमा संख्या अस्ति। अधुनावधि देशे आहत्य 47,30,000+ लाभार्थिभ्यः कोविड 19 संक्रमण रोधि सूच्यौषधानि प्रदत्तानि। सम्प्रति देशे स्वस्थतामिति प्रवर्ध्य 96.65% संजाता अस्ति। ब्रिटेन देशस्य प्रधानमन्त्री बोरिस जॉनसन अप्रैल मासान्तं यावत् भारतम् आगमिष्यति। यूरोपीय संघात् ब्रिटेनस्य पृथक्तानन्तरं श्रीमतः जॉनसनस्य इयं प्रथमा अन्ताराष्ट्रिया यात्रा भविष्यति। इतः पूर्वं जनवरी मासे एव तस्य भारत यात्रायाः योजना आसीत्, या हि ब्रिटेन देशे प्रवृद्धं कोरोना प्रकोपम् अभिलक्ष्य अग्रेसारिता। उभयोः देशयोः व्यापारिक सम्बन्धानां सुदृढीकरणं तस्य यात्रायाः मुख्यम् उद्देश्यम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य फिनलैण्ड प्रधानमन्त्रिणा सना मरीनेन समं दृश्य श्रव्य संवाद तन्त्र द्वारा एकस्मिन् शिखरोपवेशने सम्भाषयिष्यते। अत्र उपवेशने उभौ नेतारो द्विपाक्षिक सम्बन्धानां सम्पूर्ण परिदृश्यम् अभिलक्ष्य परिचर्चिष्यतः। एतदतिरिच्य एतौ क्षेत्रीय वैश्विक पारस्परिक हित विषयेष् अपि सविस्तरं विचारणां करिष्यतः। अस्मदीय वार्ताहर विज्ञापयति यत् अनेन उपवेशनेन भविष्यत्काले भारत फिनलैण्डयो मध्ये सहयोग विस्ताराय प्रागरूपम् अपि निर्मास्यते। अन्ते क्रीडा वार्तासु भारत इंग्लैण्डयो मध्ये अनुवर्तमानाया 20-20 क्षेपचक्रीय क्रिकेट स्पर्धा मालिकाया तृतीया स्पर्धा अद्य अहमदाबादे नरेन्द्र मोदी क्रीडांगणे आयोज्यते। आकाशवाण्याः अस्याः स्पर्धायाः साक्षाद् विवरणं सायं 6:30 FM रेनबो अतिरिक्त प्रवाहिनीभिः प्रसार्यते। पञ्चस्पर्धात्मिकायां श्रृंखलायाम् अस्याम् उभयदले प्रत्येकम् अंकद्वयम् अर्जित्वा सम्प्रति तुल्यबले स्तः। अन्ते मुख्यवार्ताः पुनरेकदा। केन्द्रीय मन्त्रिमण्डलेन विकास वित्त संस्थानस्य संघटनाय स्वीकृतिः प्रदत्ता। संस्थेयं विपणिभ्यः विपुल राशि संचयने दीर्घकालिक वित्त संरक्षणे च विशेष भूमिकां निर्वक्ष्यति। अन्तःसंसदीय संघस्य अध्यक्षः द्वारते पैचको उक्तवान् यत् विश्वस्य बृहत्तम लोकतन्त्रं भारतं स्वीय नागरिकाणां राजनैतिक धार्मिक संस्थानानां च सम्मानाय प्रसिद्धम् अस्ति। असम पश्चिम बंगाल तमिलनाडु केरल पुदुच्चेरीषु नैर्वाचनिक प्रचाराभियानानि परां काष्ठां भजन्ते। वित्तमन्त्री निर्मला सीतारमणः उक्तवती यत् केन्द्रं भारतीय रिजर्व बैंकेन सह निरन्तरं सम्पर्के अस्ति, येन भावि वित्तकोष विनियमने कुत्रापि अनियमितता न स्यात्। अपि च भारत इंग्लैण्डयोः मध्ये अनुवर्तमानायाः 20-20 क्षेपचक्रीयायाः क्रिकेट स्पर्धा मालिकायाः तृतीया स्पर्धा अद्य अहमदाबादे नरेन्द्र मोदी क्रीडांगणे आयोज्यते। इति वार्ताः।